अथ श्रीघटिकाचलहनुमत्स्तोत्रम्। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं हयाञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरधूतिनिभं वन्देऽहं पवनात्मजम्। कौपिनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकाय धरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नरसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्दे हैमितविक्रमं। पद्मरागारूढमणिशोभितं कामरूपिणं परिजाततरुस्थं च वन्देऽहं वनचारिणम्। रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठे नित्यं प्रातःकाले द्विजोत्तमः तस्याभीष्टं ददात्याशु रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं हयाञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरधूतिनिभं वन्देऽहं पवनात्मजम्। कौपिनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकाय धरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नरसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्दे हैमितविक्रमं। पद्मरागारूढमणिशोभितं कामरूपिणं परिजाततरुस्थं च वन्देऽहं वनचारिणम्। रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठे नित्यं प्रातःकाले द्विजोत्तमः तस्याभीष्टं ददात्याशु रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं हयाञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरधूतिनिभं वन्देऽहं पवनात्मजम्। कौपिनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकाय धरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नरसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्दे हैमितविक्रमं। पद्मरागारूढमणिशोभितं कामरूपिणं। परिजाततरुस्थं च वन्देऽहं वनचारिणम्। रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा। देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठे नित्यं प्रातःकाले द्विजोत्तमः। तस्याभीष्टं ददात्याशु रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं हयाञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरधूतिनिभं वन्देऽहं पवनात्मजम्। कौपिनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकाय धरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजम्। नरसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकम्। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्दे हैमितविक्रमं। पद्मरागारूढमणिशोभितं कामरूपिणं परिजाततरुस्थं च वन्देऽहं वनचारिणम्। रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा। देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठे नित्यं प्रातःकाले द्विजोत्तमः। तस्याभीष्टं ददात्याशु रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं हयाञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरधूतिनिभं वन्देऽहं पवनात्मजम्। कौपिनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकाय धरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजम्। नरसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकम्। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्दे हैमितविक्रमं। पद्मरागारूढमणिशोभितं कामरूपिणं परिजाततरुस्थं च वन्देऽहं वनचारिणम्। रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा। देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठे नित्यं प्रातःकाले द्विजोत्तमः। तस्याभीष्टं ददात्याशु रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं योगारूढं हयाञ्जनेयं वायुपुत्रं नमाम्यहम्। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरधूतिनिभं वन्देऽहं पवनात्मजम्। कौपिनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकाय धरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजम्। नरसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं। वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्दे हैमितविक्रमं। पद्मरागारूढमणिशोभितं कामरूपिणं परिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठे नित्यं प्रातःकाले द्विजोत्तमः तस्याभीष्टं ददात्याशु रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं युगारूढं हयाञ्जनेयं वायुपुत्रं नमाम्यहं। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरधूतिनिभं वन्देऽहं पवनात्मजम्। कौपिनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकाय धरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नरसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्दे हैमितविक्रमं। पद्मरागारूढमणिशोभितं कामरूपिणं परिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठे नित्यं प्रातःकाले द्विजोत्तमः तस्याभीष्टं ददात्याशु रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं युगारूढं हयाञ्जनेयं वायुपुत्रं नमाम्यहं। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरधूतिनिभं वन्देऽहं पवनात्मजम्। कौपिनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकाय धरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नरसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्दे हैमितविक्रमं। पद्मरागारूढमणिशोभितं कामरूपिणं परिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठे नित्यं प्रातःकाले द्विजोत्तमः तस्याभीष्टं ददात्याशु रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं युगारूढं हयाञ्जनेयं वायुपुत्रं नमाम्यहं। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरधूतिनिभं वन्देऽहं पवनात्मजं। कौपिनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकाय धरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नरसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्दे हैमितविक्रमं। पद्मरागारूढमणिशोभितं कामरूपिणं परिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठे नित्यं प्रातःकाले द्विजोत्तमः तस्याभीष्टं ददात्याशु रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं युगारूढं हयाञ्जनेयं वायुपुत्रं नमाम्यहं। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरधूतिनिभं वन्देऽहं पवनात्मजं। कौपिनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकाय धरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नरसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्दे हैमितविक्रमं। पद्मरागारूढमणिशोभितं कामरूपिणं परिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठे नित्यं प्रातःकाले द्विजोत्तमः तस्याभीष्टं ददात्याशु रामभक्तो महाबलः। शङ्खचक्रधरं देवं घटिकाचलवासिनं युगारूढं हयाञ्जनेयं वायुपुत्रं नमाम्यहं। भक्ताभीष्टप्रदातारं चतुर्बाहुविराजितं दिवाकरधूतिनिभं वन्देऽहं पवनात्मजं। कौपिनमेखलासूत्रं स्वर्णकुण्डलमण्डितं लङ्घिताब्धिं रामदूतं नमामि सततं हरिं। दैत्यानां नाशनार्थाय महाकाय धरं विभुं गदाधरकरो यस्तं वन्देऽहं मारुतात्मजं। नरसिंहाभिमुखो भूत्वा पर्वताग्रे च संस्थितं वाञ्छन्तं ब्रह्मपदवीं नमामि कपिनायकं। बालादित्यवपुष्कं च सागरोत्तारकारकं समीरवेगं देवेशं वन्दे हैमितविक्रमं। पद्मरागारूढमणिशोभितं कामरूपिणं परिजाततरुस्थं च वन्देऽहं वनचारिणं। रामदूत नमस्तुभ्यं पादपद्मार्चनं सदा देहि मे वाञ्छितफलं पुत्रपौत्रप्रवर्धनम्। इदं स्तोत्रं पठे नित्यं प्रातःकाले द्विजोत्तमः तस्याभीष्टं ददात्याशु रामभक्तो महाबलः।